ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीज मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रम निलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थ समर्थं श्री गुरुक्षेत्रम्। श्री गुरुक्षेत्र अंकुर मंत्र। ॐ रामात्मा श्री दत्तात्रेयाय नमः। ॐ राम प्राण श्री हनुमन्ताय नमः। ॐ राम वरदायिनी श्री महिषासुरमर्दिन्यै नमः। ॐ राम नाम तनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमन्ताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीज मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रम निलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थ समर्थं श्री गुरुक्षेत्रम्। श्री गुरुक्षेत्र अंकुर मंत्र। ॐ रामात्मा श्री दत्तात्रेयाय नमः। ॐ राम प्राण श्री हनुमन्ताय नमः। ॐ राम वरदायिनी श्री महिषासुरमर्दिन्यै नमः। ॐ राम नाम तनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमन्ताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीज मंत्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं। क्लीं चामुण्डायै विच्चे सर्वकोपप्रशमनम् श्रीगुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रमनिलयम् श्रीगुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थसमर्थं श्रीगुरुक्षेत्रम्। श्रीगुरुक्षेत्र अङ्कुरमन्त्र। ॐ रामात्मा श्रीदत्तात्रेयाय नमः। ॐ रामप्राण श्रीहनुमन्ताय नमः। ॐ रामवरदायिनी श्रीमहिषासुरमर्दिन्यै नमः। ॐ रामनामतनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमन्ताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीजमन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रमनिलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थसमर्थं श्री गुरुक्षेत्रम्। श्री गुरुक्षेत्र अङ्कुरमन्त्र। ॐ रामात्मा श्री दत्तात्रेयाय नमः। ॐ रामप्राण श्री हनुमन्ताय नमः। ॐ रामवरदायिनी श्री महिषासुरमर्दिन्यै नमः। ॐ रामनामतनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमन्ताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीजमन्त्र। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रमनिलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थसमर्थं श्री गुरुक्षेत्रम्। श्री कुरुक्षेत्र अंकुर मंत्र। ओम रामात्मा श्री दत्तात्रेयाय नमः। ओम राम प्राण श्री हनुमंताय नमः। वरदायिनी श्रीमहिषासुरमर्दिन्यै नमः। ॐ रामनामतनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमंताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीज मंत्र। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रम निलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थ समर्थं श्री गुरुक्षेत्रम्। श्री गुरुक्षेत्र अंकुर मंत्र। ॐ रामात्मा श्री दत्तात्रेयाय नमः। ॐ राम प्राण श्री हनुमंताय नमः। ॐ राम वरदायिनी श्री महिषासुरमर्दिन्यै नमः। ॐ राम नाम तनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमंताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनस्सामर्थ्यदाता श्री अनिरुद्धाय नमः। ॐ श्री दत्तगुरवे नमः। श्री गुरुक्षेत्र बीज मंत्र। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वबाधा प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वपाप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं क्रीं क्लीं चामुण्डायै विच्चे सर्वकोप प्रशमनम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे त्रिविक्रम निलयम् श्री गुरुक्षेत्रम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सर्वसमर्थं सर्वार्थ समर्थं श्री गुरुक्षेत्रम्। श्री गुरुक्षेत्र अंकुर मंत्र। ॐ रामात्मा श्री दत्तात्रेयाय नमः। ॐ राम प्राण श्री हनुमंताय नमः। ॐ राम वरदायिनी श्री महिषासुरमर्दिन्यै नमः। ॐ राम नाम तनु श्री अनिरुद्धाय नमः। श्री गुरुक्षेत्र उन्मीलन मंत्र। ॐ मानव जीवात्मा उद्धारक श्री रामचंद्राय नमः। ॐ मानव प्राण रक्षक श्री हनुमंताय नमः। ॐ मानव वरदायिनी श्री अल्लादिन्यै नमः। ॐ मानव मनः। सामर्थ्यदाता।